युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तं कङ्कमृत्यन्ता प्राप्नुया मानवाः शुभम् सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् जगत्प्रभं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सतो स्थितः तमेव चार्त्यं नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्मिच्च यजमानः स्तमेव च अनादिनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनो लोकनादं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽखितमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शोद्धवो भानुर्दिबीजम् देवकी नन्दनषष्ठेति शक्तिः बुद्धवक्षो वनो देविति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शाङ्गदन्वा गदाधर इत्यस्रम् रदाङ्गपाणिरक्षोभ्योति नेत्रम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् ध्यानं क्षीरोदन्वत्प्रदेशे शिशिमलसुगते मौक्तिका माला क्लस्वासनस्तः स्फटिकमणिनिभैः मक्तिकैः मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैर्व्रजतैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयात् अधिनल्यगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाविर्यचन्द्रसूर्यवचनेत्रे कर्णावासा शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तःसं विश्वसुरदं गगगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृश्यं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिगुरुध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सचङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तवं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बदश्यामम् आयताक्षम् अलङ्कृतम् चन्द्राननं चतुर्बाहं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यं सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वः
స్థానోర్భూతానిద్రవ్యః సంభవో భావనో భర్త ప్రభుః ప్రభురీశ్వరः స్వయంభూ శంభురాదిత్య పుష్కరాక్షో మహాస్వనః అనాధినిధనో ధాత విధాత ధాతురుత్తమః అప్రమేయో ఋషికేశ పద్మనాభో మరప్రభుః